ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां तत्र धात्वर्थस्य कर्मत्वेन करणत्वेनाद्यन्वयः को भवति इति विचारः कृतः आसीत्। तत्र पुनः विशेषतः धात्वर्थस्य कर्मत्वकरणत्व अन्यतरसंसर्गेणैव अन्वयः इति पूज्यपादानाम् अभिप्रायः। कर्मत्वकरणत्वादिकं तु प्रकारविधिना भासते, धातुना तल्लक्ष्यते इति साम्प्रदायिकानां प्रा इति उभयमपि दृष्टमासीत्। इदानीं द्वितीयभागः, तत्र सम्बुद्ध्यर्थनिरूपणं प्रथमतः। आदिमभागे तावत् आख्यातस्य यः विधिरूप अर्थः सः विशेषतः विचारितः अस्ति विधिवादे। धर्मलक्षणम् अनन्तरं विधेः स्वरूपादिकं विशेषतः विचारितः आसीत्। तदुत्तरकाले भावनायाः विषयः, भावना धात्वर्थातिरिक्तमित्यादि विशेषतः विचारः तत्र कृतः। अनन्तरं धात्वर्थः कः, सर्वेषां भावनायाः मुख्यविशेषत्वम् इत्येवं धात्वर्थः कः इत्यादि विचारः। धात्वर्थादनन्तरं पुनः ततः पूर्वं आख्यातेन अन्यद् यद्यद् बुध्यते सङ्ख्याकालादिकं तत्सर्वं भावनायां केन केन सम्बन्धेन अन्वयते इति। तदुत्तरकाले धातोः अर्थः कः इत्यत्र विप्रतिपत्तिः आसीत्, तत्सर्वं निरूपितम्। अनन्तरं धात्वर्थस्य प्रकारत्वमस्ति वा इत्येवं रीत्या विचारः कृतः। आहत्य आख्यातान्तस्य सर्वोऽपि विचारः प्रथमभागे समाप्तः। द्वितीयभागे सुबन्तस्य विचारः क्रियते। तत्र प्रथमतः प्रथमाविभक्तेः एव, यतोहि प्रथमोपस्थितिः प्रथमाविभक्तेर्भवति इति कृत्वा प्रथमाविभक्तेः अर्थः कः इत्यादि विचारः क्रियते। तद्वारा तस्याप्यर्थस्य भावनायामेव अन्वयः भवति इत्येवं निरूपणं। नाम भावना अनुतगत्वभावनायाः एव मुख्यविशेषत्वं व्यवस्थाप्यते। तद्वारा प्रथमायाः अर्थः कः इति सम्बुद्ध्यर्थ, तत्रापि पुनः सम्बोधनप्रथम अन्याप्रथम असम्बुद्धिप्रथम सम्बोधनप्रथमायाः प्रथमतः विचारः क्रियते इति स्थितिः। यथा सम्बुद्ध्यर्थ निरूपणं, तत्रापि सुबर्थस्य भावनान्वयनिरूपणं, सुबर्थोऽपि भावनायाम् अन्वयति। एवं सुबर्थस्यापि इदं तु व्यापकरूपेण इदानीम् उच्यते। एवं सुबर्थस्यापि लिङ्गसङ्ख्याभिन्नस्य तस्यामेव अन्वयः प्रकारतया इति ज्ञेयम्। एवं तत्र यथा आख्यातोपात्तकालसङ्ख्यादीनां विद्यादीनां च यथा भावनायामन्वयः, धात्वर्थस्य च यथा अन्वयः, तद्वत् सुबर्थस्यापि सर्वस्यापि सुबर्थस्य, सर्वस्य न लिङ्गसङ्ख्याभिन्नस्य सर्वस्यापि सुबर्थस्य तत्र तस्यामेव भावनायामेव अन्वयः प्रकारतया भावनायामेव अन्वयः स्वीक्रियते, अन्यत्र अन्वयः नास्ति। तत्र अधिकरणस्थले वा भवतु, षष्ठीस्थले वा भवतु, साक्षात्सम्बन्धेन अन्यत्र अन्वयः वक्तुं शक्यते इत्यादि साक्षात्सम्बन्ध लोभेन, साक्षात्सम्बन्धलाभादिलोभेन अन्यत्र अन्वयः इत्यादि तु नास्ति, भावनायामेव अन्वयः स्वीक्रियते इति तन्निरूपणं क्रियते। तथा हि तत्र इदानीं विशेषतः विवेकः क्रियते। इदं तु सामान्यतः प्रतिज्ञा, इयं तु सामान्यतः प्रतिज्ञा, सुबर्थस्यापि लिङ्गसङ्ख्याभिन्नस्य तस्यामेव अन्वयः। तर्हि कः कः सुबर्थः सम्भाव्यते इति तु विशेषतः विचारः। तथा हि प्रथमार्थस्तावत् लिङ्गसङ्ख्याभिन्नः कस्यां प्रकारत्वेन अन्वयते। प्रथमायाः कश्चन अर्थः तादृश प्रथमायाः अर्थस्यापि लिङ्गसङ्ख्याभिन्नस्य, यतोहि लिङ्गस्य वा सङ्ख्यायाः वा तत्र कारके एव अन्वयः इष्यते। समान अभिधानश्रुत्या लिङ्गसङ्ख्ययोः कारके अन्वयः इष्यते इति कृत्वा लिङ्गसङ्ख्याभिन्नस्य सुबर्थस्य प्रकारत्वेन अन्वयः इति, तत्र प्रथमार्थोऽपि तावद् वर्तते, तस्यापि प्रकारत्वेन अन्वयः स्वीक्रियते इति अवान्तरप्रतिज्ञा।
पूर्वं तावत् सुबर्थस्यापि इत्यादि व्यापकरूपेण प्रतिज्ञा, एवम् अवान्तरप्रतिज्ञा प्रथमासम्बन्धित्वेन। तत्र पुनः प्रश्नः, प्रथमाविभक्तेः कश्चन अर्थः अपेक्षते इति निर्बन्धो नास्ति। न केवला विभक्तिः प्रयोक्तव्या नापि न केवला प्रकृतिः प्रयोक्तव्या नापि प्रत्ययः इति नियमः अस्ति। तस्मात् केवलस्य प्रातिपदिकस्य उच्चारणं कर्तुं न शक्यते। अतः केवलस्य प्रातिपदिकस्य प्रयोग अनर्हत्वात् तत्र प्रथमा विभक्तिः प्रयुज्यते तावदेव। अतः तदुच्चारणं साधुत्व सम्पादनार्थमेव भवति। अन्यस्य विशेषस्य अन्यत् किञ्चित् विशेषप्रयोजनं नास्ति। अतः तत्र अर्थः अस्ति इति कथं वक्तुं शक्यते? साधुत्वार्थं यदा प्रयोगः क्रियते तत्काले तस्य अर्थाद्यपेक्षा न भवति किल इत्येवं शङ्का। न च तस्याः साधुत्वमात्रार्थम् उच्चारणेन तदर्थे मानाभावः। तस्याः विभक्तेः, प्रथमायाः विभक्तेः साधुत्वमात्रार्थम् उच्चारणं क्रियते। साधुत्वं कथम्? यदेदुक्तं न केवला प्रकृतिः प्रयोक्तव्या नापि प्रत्ययः इत्यनेन केवलप्रातिपदिकस्य प्रयोग अनर्हत्वात् तस्य साधुत्वसिद्ध्यर्थं च प्रत्ययोऽपि तत्र उच्चार्यते तावदेव। अतः तस्य कश्चन अर्थः अस्ति इत्यत्र किञ्चित् प्रमाणं नास्ति। अर्थः अस्ति नाम पदस्य अयम् अर्थः भवति इत्यत्र किञ्चित् प्रमाणं वक्तव्यं भवति। नाम लोके तथा प्रतीतिः अपेक्षते। अन्वयव्यतिरेकाभ्यां कश्चन अर्थः प्रतीयते इत्येवं किञ्चित् वक्तव्यं भवति। तथा तु नास्ति। इदानीम् उदाहरणार्थं रामः सुन्दरः इत्येवम् उक्तं। राम सुन्दराभिन्नः रामः इति प्रतीयते। अभेदस्तु संसर्गमर्यादया लभ्यते। तदपेक्षया अतिरिक्तः कश्चन अर्थः तत्र न प्रतीयते। प्रथमा अस्ति चेदपि अर्थः न प्रतीयते। अतः एवं रीत्या तत्र विशेषतः कश्चन अर्थः न प्रतीयते। अतः अनुभवानुरोधेन अर्थः इत्यादि तु वक्तुं न शक्यते। अनुभवस्तथा न वर्तते। अनन्तरं प्रमाणम्, अन्यत् किञ्चित् प्रमाणमिति चेत् सूत्रादिकम् इत्यादाय उच्यते चेत् सूत्रादिकमपि साधुत्वार्थेव पर्यवसन्नं भवति। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथम इत्येवमस्ति। प्रातिपदिकस्य अर्थः सेव प्रथमायाः अर्थः इति तादृशद्विरुक्तिसम्पादनं क्रियते सूत्रेण। तर्हि तत् साधुत्व अन्वाख्यानार्थमेव अस्ति। तत्र पुनः प्रातिपदिकस्य अर्थः न भवति इत्येवं पुनः शङ्का स्यात्। अतः एवं प्रश्नः, मानं किञ्चित् नास्ति, अनुभवः तथा न वर्तते। सूत्रं स्वीक्रियते चेत् सूत्रस्य पुनः विशेषतः अन्यथा नयनमपि कर्तुं शक्यते। यतोहि द्विरुक्तिमेव सूत्रानुसारेण द्विरुक्तिः एव स्यात्। द्विवारं प्रातिपदिकार्थस्य बोधः स्यादित्याद्यापत्तिरस्ति। विशेषतः किञ्चित् तत्र प्रबलं प्रमाणं नास्ति किल इति शङ्का। तत्र उच्यते सम्बोधने अभिमुखत्वस्यापि भासमानत्वेन तदसिद्धेः। अस्तु, प्रथमा द्विविधा, सम्बोधनप्रथमा असम्बुद्धिप्रथमा। तत्र अस्मिन् प्रकरणे तावत् सम्बोधनप्रथमायाः निरूपणं क्रियते। असम्बुद्धिप्रथमायाः अग्रिमप्रकरणे विचारः क्रियते इति। प्रथमतस्तावत् सम्बुद्धिप्रथमाया वर्तते, तस्याः प्रथमायाः सम्बोधनम् अर्थः। तदेव सम्बोधनम् अर्थः इत्यपेक्षा अभिमुखत्वम् अर्थः इति अत्र लिखितं स्पष्टमेव। अभिमुखत्वम् अर्थः वर्तते, तादृश अर्थस्य भासमानत्वेन तदसिद्धे। इदं तु अनुभवारूढं वर्तते। हे चैत्र त्वं गामानय इत्यादि किञ्चिदेवम् उक्तं चेत् तत्र चैत्र इत्यत्र अभिमुखत्वादि सम्बोधनप्रथमास्थले अन्यः कश्चन अर्थः प्रतीयते, अभिमुखत्वरूपार्थः प्रतीयते। सा च प्रतीतिः एतद्बलादेव एतद् किं सम्बोधनप्रथमबलादेव वर्तते, हे हरे इत्यादिषु स्थलेषु। अतः सम्बोधनप्रथमायाः अपि कश्चन अर्थः अभिमुखत्वादिरूपार्थः अस्तीति कृत्वा साधुत्वमात्रार्थमुच्चारणं प्रथमायाः इत्यादि वक्तुं न शक्यते तदसिद्धेः। यत् या शङ्का पूर्वं कृता, साधुत्वमात्रार्थमुच्चारणेन तदर्थे मानाभावः, अर्थः कश्चन नास्ति इति यदुक्तं तन्न इत्येवम् अर्थः। इत्येवं रूपेण अर्थः कश्चन अस्ति, अभिमुखत्वादिरूप अर्थः कश्चन वर्तते इत्यंशः एतावता साधितः अस्ति।
तदुत्तरकाले व्याख्यानम्। एवं धात्वर्थस्य भावनायामेव अन्वयः इति सिद्धान्तमुपपाद्य वस्तुतस्तु वक्ष्यमाणरीत्या अन्यसुबन्तार्थवत् एककार्यकारणभावकल्पनानुरोधेन इति पूर्वोक्तार्थनिर्वहणाय सुबर्थस्यापि भावनायामेव प्रकारतयान्वयः इत्याग्रन्थसमाप्तिनिरूपयति। एवं सुबर्थस्यापि इति पूर्वं धात्वर्थस्य भावनायामेव अन्वयः इति अंशः निरूपितः। तत्रैव वस्तुतस्तु वक्ष्यमाणरीत्या अन्यसुबन्तार्थवत् अन्यः कश्चन सुबन्त एतद् सुबन्तार्थवत् अन्यत्र द्वितीयादिषु स्थलेषु ओदनं पचति इत्यादिषु अन्यसुबन्तार्थवत् एककार्यकारणभावकल्पनालाघवानुरोधेन इत्येवं तत्र पूर्वं निरूपितं। सुबर्थः तत्र दृष्टान्तत्वेन अन्यसुबर्थः दृष्टान्तत्वेन दत्तः। अतः तत्र सुबर्थस्यापि भावनायां प्रकारत्वेन अन्वयः अस्ति इति निरूपणीयमापन्नं। तद् ग्रन्थसमाप्तिपर्यन्तमपि तस्यैव विचारः भवति इत्येवम्। एवं सुबर्थस्यापि इति एवम् इत्यस्य धात्वर्थवत् यथा धात्वर्थः प्रकारत्वेन अन्वेति तद्वत् सुबर्थोऽपि लिङ्गसङ्ख्या भिन्नः सुबर्थोऽपि भावनायां प्रकारत्वेन अन्वेति इत्येवम्। यद्यपि प्रथमार्थस्य कालादिसाधारण्येन आख्यातार्थकृतावन्वयः प्राक् प्रतिपादितः तथापि तत्र प्रथमायाः अर्थो न विचारितः सोऽप्यवश्यं विचार्यः एव तद्विषये नैयायिकानां विप्रतिपन्नत्वात्। अयं विचारः किमर्थं क्रियते? प्रथमार्थस्य कालादिसाधारण्येन आख्यातार्थकृतावन्वयः प्राक् प्रतिपादितः नाम निपातोपसर्गातिरिक्त निपात उपसर्ग अतिरिक्त निपातोपसर्गप्रातिपदिकातिरिक्तः यः प्रातिपदिकातिरिक्तशब्दगम्यः यः लिङ्गसङ्ख्याव्यतिरिक्तः अर्थः सुबाद्यर्थः तन्निष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति लिङ्ग अनन्वयी भावनोपस्थितिः विशेष्यतासम्बन्धेन कारणमित्येवम् एककार्यकारणभावनिरूपणकाले कालादिसाधारण्येन सुबर्थस्यापि तत्र भावनायां प्रकारत्वेन अन्वयः उक्तः। यतोहि लिङ्गसङ्ख्या प्रातिपदिकाद्यतिरिक्तशब्दगम्यः लिङ्गसङ्ख्या नाम लिङ्गसङ्ख्या उपसर्गनिपातप्रातिपदिकातिरिक्तशब्दगम्यः लिङ्गसङ्ख्याव्यतिरिक्तः अर्थः इत्यनेन सुबर्थः तत्र अवश्यं स्वीक्रियते एव। तर्हि तत्र व्यापक एककार्यकारणभावनिरूपणान्यथानुपपत्य कालादिसाधारण्येन एकः कश्चन सुबर्थस्यापि भावनायामेव अन्वयः इत्येवम् अंशः तत्र उक्तः एव अस्ति। तर्हि अत्र पुनः प्रतिपादनं किमर्थं क्रियते? अयम् अंशः प्राक् प्रतिपादितः एव इति चेत् सत्यं। तथापि तत्र प्रथमायाः अर्थः न विचारितः सः अपि अवश्यं विचार्यः एव। तत्र सामान्यतः उक्तं प्रकारो भवति इति तावतापि प्रथमाविभक्तेरर्थः कः इति तु विचारस्तत्र न कृतः सः अवश्यं विचार्यः एव। अतः तत्र प्रथमायाः अर्थविचारपुरस्सरम् अन्वयः उच्यते। अर्थः किमर्थं विचारणीयः इति चेत् तद्विषये नैयायिकानां विप्रतिपन्नत्वात् तथा विप्रतिपत्तिरस्ति नैयायिकानां। किञ्च न केवलं प्रथमार्थस्यैव भावनायाम् अन्वयः किन्तु सुबर्थमात्रस्य इत्याशयेन एतत् प्रकरणारम्भः इति उच्यते। प्रथमार्थ एव विप्रतिपत्ति नाम प्रथमार्थस्यैव सर्वोऽपि सुबर्थः लिङ्गसङ्ख्याव्यतिरिक्तः सर्वोऽपि सुबर्थस्तत्र अन्वेति इति निरूपणीयम्। अतः इदं प्रकरणम् आरप्स्यते इति। एतदाशने उक्तं सुबर्थस्य इत्येवम्। सुबर्थलिङ्गसङ्ख्ययोः स्वप्रकृत्यर्थे अन्वयादाः लिङ्गसङ्ख्या भिन्नस्य इति। लिङ्गस्य सङ्ख्यायाः वा प्रकृत्यर्थे अन्वयः इति अत्र उक्तं प्रकृत्यर्थे अन्वयः मीमांसकैर्न स्वीक्रियते अपि तु प्रत्ययार्थे एव अन्वयः सामानाधिकरण्यसम्बन्धेन वा निष्ठत्वादिसम्बन्धेन वा प्रत्ययार्थेव अन्वयः स्वीक्रियते। अतः लिङ्गसङ्ख्ययोः भावनायाम् अन्वयः नास्ति। अतः लिङ्गसङ्ख्या भिन्नस्य इत्युक्तं तस्यामेव नाम भावनायामेव इति। तमेवोपपादयति तथा हि इत्यादिना लोके सोजसमोट् इत्यादि पाणिनिसूत्रे च
प्रथमायाः प्राथमिकत्वात् प्रथमतस्तदर्थान्वयमाह प्रथमार्थः इति। तथा हि इत्यादिना उपपादनमारप्स्यते। तत्रापि प्रथमायाः एव किमर्थम् आदौ निरूपणं क्रियते इति चेत् लोकानुरोधेन लोके प्रथमायाः प्रथमसङ्ख्याविशिष्टस्य प्रथमतः निरूपणं भवति इति। मुख्यं वा पूर्वचोदनाल्लोकवत् इत्यादिन्यायेन स्वौजसमोक्ष इत्यादिसूत्रेपि पाणिनीयसूत्रेपि प्रथमायाः प्राथमिकत्वं वर्तते, अतः प्रथमायास्तदर्थान्वयमाह प्रथमार्थः इति। प्रथमार्थस्तावत् तावदित्यस्ति। तावन्नाम तत्र वाक्यालङ्कारे प्रयुक्ते विशेषतः अर्थः कश्चन नास्ति न चेति। न च तस्याः साधुत्वमात्रार्थमुच्चारणेन इति नैयायिकमतेन इयमाशङ्का। साधुत्वमात्रार्थमिति न केवला प्रकृतिः प्रयोक्तव्या इति नियमेन प्रत्ययं विना केवलप्रातिपदिकरूपप्रकृतेः प्रयोग अनर्हतया तन्नियमपरिपालनायैव प्रथमा प्रयुज्यते, न तु तस्याः अर्थवत्वम् इति भावः। न केवला प्रकृतिः इत्यादि न्यायेन प्रत्ययं विना केवलप्रातिपदिकस्य उच्चारणं कर्तुं न शक्यते, प्रयोगः अनर्हत्वमस्ति। अतः तादृशनियमः पालनीयः इति कृत्वा प्रथमायाः प्रयोगः क्रियते, तस्याः कश्चन अर्थः नास्ति इत्येवं। तदर्थे मानाभावः लिङ्गसङ्ख्याव्यतिरिक्तप्रथमार्थे किञ्चित् प्रमाणं नास्ति इति। समाधानं सम्बोधने इति। सम्बोधने अभिमुखत्वस्यापि भासमानत्वेन सम्बोधनप्रथमायाम् इत्यर्थः। तदसिद्धेः साधुत्वमात्रार्थम् उच्चारणम् इति यदुक्तं तन्न सिद्ध्यति इत्येवं। तत्र प्रथमायाः कश्चन अर्थः वर्तते, अभिमुखत्वादिरूपार्थः अस्ति इत्येवं तत्र निरूपणं कृतम्। इदानीं तत्र तस्य स्वरूपं किम् इति विचार्यते। सम्बुद्ध्यर्थस्वरूपं तच्च अभिमुखत्वम् इति। प्रकृतशाब्दबोध आश्रयत्वप्रकारक वक्तृभिन्नविशेष्यक वक्तृच्छाविषयीभूत शाब्दज्ञानवत्वं तच्च अभिमुखत्वं नाम किम् इति चेत् अभिमुखत्वस्य परिष्कारः अत्र प्रकृतशाब्दबोध आश्रयत्वप्रकारक वक्तृभिन्नविशेषिकाया वक्तृच्छा वक्तुः इच्छा। कीदृशी वक्तुः इच्छा? अयं प्रकृतशाब्दबोधवान् भवतु इत्येवं वक्तुः इच्छा। तदेव अत्र प्रकारविशेष्यभावपुरस्कारेण निरूपितमस्ति। प्रकृतशाब्दबोध आश्रयवान् भवतु इति इच्छा। प्रकृतशाब्दबोध प्रकारिका इच्छा। विशेष्यः कः इति चेत् वक्तृभिन्न। अयं नाम पुरोवर्ति वक्तुः अपेक्षनीयमेन भिन्नः भवति। अतः पुरोवर्ति तत्र वक्तृभिन्नविशेष्यका या वक्तृच्छा अयं प्रकृतशाब्दबोधाश्रयः भवतु इति। तादृशी या वक्तुः इच्छा तद्विषयीभूतः यः शाब्दबोधः तद्विषयीभूतं यत् शाब्दज्ञानम् अत्र यत् प्रविष्टं शाब्दबोधाश्रयत्वमित्यत्र प्रकारतावच्छेदवक्तौ शाब्दबोधः प्रविष्टः। तादृशशाब्दबोधवत्वमेव किं भवति? अभिमुखत्वम् इत्येवं। तत् शाब्दबोधवत्वं तत्र पुरोवर्तिनि पुरुषे वर्तते इति कृत्वा तस्य अभिमुखत्वम् इति प्रतिपादनं कर्तुं शक्यते। अभिमुखत्वलक्षणसमन्वयस्तत्र कर्तुं शक्यते। वक्तुः एतादृशी इच्छा पूर्वं या उक्ता, अयं शाब्दबोधवान् अयं पुरोवर्तिपुरुषः मदुक्त नाम प्रकृतशाब्दबोधवान् भवतु इत्येवमिच्छा। तर्हि पुरोवर्ति यस्य मया प्रयुक्तस्य वाक्यस्य अथवा मया प्रयुक्तेन वाक्येन यस्य शाब्दबोधो भवतु इति अस्माभिः किं क्रियते? विवक्ष्यते। सः पुरुषः सम्बोध्यो भवति इत्येवम् अभिप्रेत्य इदं लक्षणम् अभिहितमस्ति। किन्तु इदं तत्र अन्यत्रापि अतिप्रसक्तं भवति। यथा सामान्यतः तत्र सन्दिग्धसाध्यवत्वमित्येवं सामान्यतः यदि निरूप्यते, संशयविषयीभूतसाध्यवत्वम् इत्यादि
तत्र पुनः विशेषतः साध्यप्रकारकसंशयविशेषत्वमित्यादि यथा परिष्कारः क्रियते। सन्देहविषयीभूतं यत् साध्यं तादृशसाध्यवत्वम् इत्यादि परिष्कारः यथा त्यज्यते तत्र दोषो भवति इति कृत्वा तद्वत् अत्रापि दोषः भवति इति अयमपि परिष्कारस्त्यज्यते। कः दोषः इति चेत् प्रकृतशाब्दबोध आश्रयत्वप्रकारकवक्तृभिन्नविशेषिका वक्तृच्छा नाम अयं शाब्दबोधवान् भवतु इत्येव। अयं शाब्दबोधवान् भवतु इति इच्छा। परन्तु तादृश इच्छा विषयीभूतः यः शाब्दबोधः तत् अन्यस्यापि भवितुम् अर्हति। कथम् इति चेत् अन्यः कश्चन पुरुषः समीपे स्थितः अस्ति, सः सम्बोध्यो नास्ति, उदासीनः कश्चन पुरुषः अस्ति, वाक्यश्रवणान्यथानुपपत्य तस्यापि बोधो भवति, शक्तिज्ञानादिकम् अस्ति इति कृत्वा तस्यापि एतस्माद् वाक्यात् बोधो भवति, परन्तु तस्य बोधो भवतु इति वक्तुः इच्छा नास्ति इत्येवमस्ति स्थितिः। परन्तु शब्दः श्रुतः, वाक्यं श्रुतमस्ति इत्येतावन्मात्रेण तस्यापि शाब्दबोधो भवति इति स्थितिः। अतः तादृशवक्तृ इच्छा विषयीभूतः यः शाब्दबोधः तद्वत्त्वम् उदासीनपुरुषेऽपि वर्तते। प्रकृतशाब्दबोध आश्रयत्वप्रकारक वक्तृभिन्नविशेष्यक या वक्तृच्छा तादृशवक्तृच्छा विषयीभूतशाब्दबोधः यथा अस्य तादृश इच्छाविषयीभूतस्य पुरुषस्य अयं पुरुषः शाब्दबोधवान् भवतु इत्यत्र अयम् इति सामान्यतः यः विवक्ष्यते तस्य यथा शाब्दबोधवत्वमस्ति उदासीनस्यापि पुरुषस्य तादृशशाब्दबोधवत्वमस्ति इति कृत्वा उदासीनपुरुषे अभिमुखत्वम् आपद्यते, नाम अभिमुखत्वलक्षणस्य अतिव्याप्तिः स्यात्। अतस्तद्वारणार्थं द्वितीयं लक्षणमुच्यते प्रकृतशाब्दबोधनिष्ठविषयता निरूपित वक्तृभिन्ननिष्ठ वक्तृच्छाविषयतावत्वं वा इत्येवं द्वितीयलक्षणं विहितम्। प्रकृतशाब्दबोधनिष्ठविषयता निरूपित प्रकृतशाब्दबोधनिष्ठ प्रकारता निरूपित वक्तृभिन्ननिष्ठाया वक्तृच्छा विशेष्यता तद्वत्वम् इत्येवम्। यथा तत्र साध्यप्रकारकसंशयविशेषत्वं सन्दिग्धसाध्यवान् पक्षः इति तर्कसङ्ग्रहादौ वर्तते, तथापि तत्र एवं रीत्या श्रमः भवति। अतः तत्र लक्षणान्तरं क्रियते साध्यप्रकारकसंशयविशेष्यत्वम् इत्येवं यथा क्रियते तद्वदत्रापि। प्रकृत शाब्दबोधनिष्ठ प्रकारता निरूपित या वक्तृभिन्ननिष्ठा वक्तृच्छा विषयता उदासीनपुरुषे वारणं कथम् अत्र प्रथमतः समन्वयः यः अभिमुखः अभिमुखत्वेन यस्य एतदपेक्षा अस्ति पूर्वोक्त एव इच्छा आकारः स एव अयं शाब्दबोधवान् भवतु इति वक्तुः इच्छा, तर्हि प्रकृतशाब्दबोधवान् भवतु इति वक्तुः इच्छा। तादृशप्रकृतशाब्दबोधनिष्ठ शाब्दबोधवान् इति चेत् शाब्दबोधः प्रकारो भवति, तर्हि शाब्दबोधनिष्ठ प्रकारता निरूपिता या वक्तृभिन्ननिष्ठा विशेष्यता सा विशेष्यता वक्तृच्छा निरूपिता अस्ति। अतः तादृशप्रकृतशाब्दबोध निष्ठप्रकारता निरूपित वक्तृभिन्ननिष्ठा वक्तृच्छा विषयता विशेष्यता तस्मिन् पुरुषे वर्तते इति कृत्वा यस्मिन् नाम यत्र वक्तुः विवक्षा अस्ति तत्र पुरुषे वर्तते इति कृत्वा तादृशविशेष्यतावत्वमस्ति इति कृत्वा लक्षणसमन्वयः भविष्यति। पूर्वोक्त उदासीनपुरुषे अतिव्याप्तिरपि वार्यते, यतोहि तत्र प्रकृतशाब्दबोधनिष्ठ विषयता निरूपित वक्तृभिन्ननिष्ठा सः वक्तृभिन्नः भवति यद्यपि, परन्तु वक्तृच्छा विशेष्यता तस्मिन् पुरुषे नास्ति। यद्यपि सः वक्तृपेक्षया भिन्नः अस्ति तथापि तत्र वक्तृच्छा विशेष्यता न वर्तते। किमर्थम्? इच्छा कीदृशी भवति? अयं शाब्दबोधवान् भवति। तत्र 10 जनाः वर्तन्ते चेदपि पुरतः, तर्हि एकं कदाचित् सम्बुद्ध्य हे चैत्र त्वं गामानय इत्यदि उच्यते, तर्हि चैत्रस्यैव तत्र वक्तृच्छाविशेष्यत्वं वर्तते न त्वन्येषाम्। अतः प्रकृतशाब्दबोधनिष्ठ प्रकारता निरूपित वक्तृभिन्ननिष्ठ या वक्तृच्छा विशेष्यता इत्यदि उच्यते, तर्हि उदासीनेषु 10 पुरुषेषु अनेकेषु पुरुषेषु सत्सु अपि तत्र वक्तृच्छा विशेष्यता तु
एकस्मिन्नेव नाम तथा पुरुषे भवति एकस्मिन् नाम तादृश इच्छाविषयीभूते पुरुषे एव भवति उदासीने न भवति इति कृत्वा तत्र किं न भवति अतिव्याप्तेः वारणं कर्तुं शक्यते इत्येवम् अतः एवं परिष्कारः द्वितीयः परिष्कारः कृतः प्रसङ्गात् इदमपि उच्यते युष्मत्पदशक्यतावच्छेदकञ्च तदेव युष्मच्छब्दः त्वम् इत्यादि यदुच्यते तत्रापि इदमेव शक्यतावच्छेदकं विषयता निरूपित वक्तृभिन्ननिष्ठ वक्तृच्छाविषयता इत्येव तस्यापि किं भविष्यति परिष्कारः भविष्यति एवं शक्यतावच्छेदकम् इदमेव स्वीक्रियते एवं तदेव अस्ति चेदम् इदानीं लक्षणसमन्वयः प्रदर्श्यते उदाहरणादिकमादाय तत्र उदाहरणद्वयं निरूप्यते अस्ति चेदं देवदत्त गामानय इत्यादौ देवदत्त चैत्रः गामानयति इत्यादौ च देवदत्ते देवदत्त गामानय इति प्रथमं स्थलम् अत्र तावत् प्रकृतशाब्द यत्किञ्चित् उभयमपि चिन्तयितुं शक्यते प्रकृतशाब्दबोधाश्रयत्वप्रकारक वक्तृभिन्नविशेषकाया वक्तृच्छा तद्विषयीभूतशाब्दज्ञानवत्वम् अस्ति देवदत्तस्य अथवा तादृश वक्तृच्छाविशेष्यतावत्वं वा वर्तते इति कृत्वा तत्र लक्षणसमन्वयः कर्तुं शक्यते उदाहरणयोः उदाहरणद्वयं किमर्थम् अत्र निरूपितम् इति चेत् प्रथमोदाहरणे आख्यातोपात्त कृत्याश्रयः भवति अयमेव यः सम्बोध्यः स एव आख्यातोपात्तकृत्याश्रयः भवति नाम अयमेव देवदत्तस्यैव कर्तृत्वम् इति यः सम्बोध्यः स एव कर्ता इति प्रथमोदाहरणे विशेषः द्वितीयोदाहरणे तु सः केवलं सम्बोध्यः एव कर्ता त्वन्यः चैत्रः गामानयति इत्यत्र आख्यातोपात्तकृति सम्बन्धस्तु चैत्रस्यैव देवदत्तस्य नास्ति परन्तु तस्य देवदत्तस्य केवलं सम्बोध्यत्वम् इत्येवं वैलक्षण्यमस्ति इति अतः उभयथापि लक्षणसमन्वयः भवति एवं वैलक्षण्यसद्भे कर्तृत्वे सति सम्बोध्यत्वम् इति वा भवतु कर्तृत्वम् अन्यस्य सम्बोध्यत्वम् अन्यस्य इति वा स्थितिर्भवतु यदुक्तं लक्षणं तत्र समन्वयं लक्षणस्य समन्वयः भवत्येव इत्येवम् अंशः निरूपितः तस्य उक्तविधज्ञानवत्वात् प्रथमलक्षणानुसारेण तादृशवक्तृच्छाविषयीभूत शाब्दज्ञानवत्वम् अस्ति अथवा तादृशविषयतावत्वाद्वा यत्पूर्वं द्वितीयपरिष्कारानुरोधेन तादृशवक्तृच्छाविषयतावत्वमपि देवदत्तस्य वर्तते इति कृत्वा तत्र लक्षणसमन्वयः भवत्येव इति लक्षणसमन्वयः प्रदर्शितः व्याख्यानं प्रकृतशाब्दबोधे इति प्रकृतः यः शाब्दबोधः गवानयनम् इष्टसाधनं प्रतिसाध्यञ्च इत्यादि रूपः शाब्दबोधः तदाश्रयश्चैत्रादिः गामानय इत्यादिकम् उच्यते अतः गवानयनम् इष्टसाधनं कृतसाध्यम् इत्यादि रूपः यः शाब्दबोधः तदाश्रयश्चैत्रादिः तत्त्वप्रकारकं वक्तृभिन्नविशेषिकञ्च यद् वक्तृच्छाविषयीभूतशाब्दज्ञानं तद्वत्वम् इति सामान्यतः अत्र उक्तः प्रकृतः शाब्दबोधः तदाश्रयः शाब्दबोधस्य आश्रयः तत्त्वप्रकारकं तादृशशाब्दबोधाश्रयत्वप्रकारकं वक्तृभिन्नविशेष्यकं यद् वक्तृच्छाविषयीभूतशाब्दज्ञानं तद्वत्वम् अत्र वस्तुतः तत्त्वप्रकारकं वक्तृभिन्नविशेष्यकञ्च यद् वक्तृच्छा इति वक्तव्यमासीत् अत्र प्रायः मूले तथैव अस्ति दोषः वर्तते इति भाति तत्त्वप्रकारकं वक्तृभिन्नविशेषिका वस्तुतः तत्त्वप्रकारिका वक्तृभिन्नविशेषिकाया वक्तृच्छा तद्विषयीभूतशाब्दज्ञानमिति अन्यथा अत्र यदि समासः क्रियते वक्तृच्छाविषयीभूतशाब्दज्ञानम् इति यदि उच्यते तर्हि तत्त्वप्रकारकं यत् शाब्दज्ञानमिति भवति शाब्दज्ञाने आश्रयत्वप्रकारः इति नास्ति अतः अत्र ईषत् मूले व्याख्याने ईषदन्यथा निरूपणमस्ति अस्तु आशयः तादृश आश्रयो भवतु इति इच्छा तर्हि आश्रयत्वप्रकारिक वक्तृभिन्नविशेषिका या इच्छा
तद्विषयीभूतः यः शाब्दबोधः तद्वत्त्वम् इत्येवम्। चैत्रस्य एतच्छाब्दबोधो भवतु इति वक्तुरिच्छा। एतच्छाब्दबोध इत्यनेन प्रकृतत्वं द्योत्यते। ननु उदासीनेऽपि तच्छब्दश्रोतरि तादृशज्ञानवत्वात् तत्र अतिव्याप्तिः इत्यतः प्रकृतशाब्दबोधे इति। उदासीने अतिव्याप्तिवारणार्थं प्रकृतशाब्दबोधनिष्ठ इत्यादि द्वितीयः परिष्कारः आरब्धः। प्रकृतशाब्दबोधनिष्ठा विशेषणत्वाख्या या विषयता नाम प्रकारताख्या या विषयता तन्निरूपिता या वक्तृभिन्ननिष्ठा या विशेष्यत्वाख्या वक्तृच्छीया विषयता। शाब्दबोध प्रकृतशाब्दबोधनिष्ठ प्रकारता निरूपित वक्तृभिन्ननिष्ठा न विशेष्यता सा च पुनः कीदृशी वक्तृ इच्छा निरूपिता वक्तृच्छीया तादृशविशेष्यताख्याया विषयता तद्वत्त्वम्। उदासीने तादृश इच्छीय विषयतायाः अभावात् नातिव्याप्तिः। उदासीने तथा वक्तृच्छा विषयत्व सः यद्यपि पुरतः वर्तते शाब्दबोधवानपि भवति परन्तु तादृश इच्छा विषयत्वं वक्तृच्छा विषयत्वं तत्र न वर्तते इति कृत्वा तत्र अतिव्याप्तेः वारणं सुलभतया कर्तुं शक्यते इत्यभिप्रायः। तदेव सम्बोधनत्वमेव तदेव युष्मत्पदशक्यतावच्छेदकञ्च तदेव नाम सम्बोधनत्वमे युष्मत्पदशक्यतावच्छेदकमिति। प्रथमलक्षणाश्रयणाः लक्षण आश्रयणेन आह उक्तविधज्ञानवत्वमिति। उक्तविधज्ञानवत्वात् तादृशविषयतावत्वाद् इत्यस्ति। प्रथमलक्षणम् अभिप्रेत्य द्वितीयं द्वितीयलक्षणम् अभिप्रेत्य द्वितीयलक्षणाश्रयणेन तादृशविषयतावत्वाद् इति। पुनः उक्तस्वरूपस्य अतिव्याप्तिशङ्का तन्निरासौ सम्बुद्धिप्रथमार्थः तदन्वयश्च न च यत्र स्नुषां बोधयितुं कन्यां सम्बोध्य वाक्यप्रयोगः तत्र स्नुषायाम् अतिव्याप्तिः। अत्र पूर्वं किं निरूपितम् इति चेत् प्रकृतशाब्दबोधाश्रयत्वनिष्ठप्रकारता निरूपित वक्तृभिन्ननिष्ठा या वक्तृच्छा विषयता तद्वत्त्वम् इत्येव उक्तम्। परन्तु तत्र स्थितिः अनेकधा लोके सम्भाव्यते। यस्य बोधो भवतु इति इच्छा वर्तते तस्यैव सम्बोध्यत्वं स्वीकृत्य निरूप्यते चैत्रगामानय इत्येव। चैत्रस्यैव बोधो भवति इति कृत्वा उच्यते चैत्रगामानय। कदाचित् साक्षात् वक्तुं न शक्यते इति कृत्वा तत्र अन्येन मार्गेण तत्र निरूपणं क्रियते। स्नुषा काचन नूतनतया आगता अस्ति गृहे तर्हि तस्याः साक्षात् वक्तुं न शक्यते एवं न कर्तव्यम् एवमेवं कर्तव्यम् उच्यते चेत् पुनः तस्याः श्रमः भवति क्रोधः भवति अथवा इत्येवं किञ्चित् आगता इदानीमेव आगता अस्ति अतः वक्तुं न शक्यते इत्येवं भवति। अतः स्वकीयपुत्री तत्र वर्तते पुत्र्याः सम्बोधनं कृत्वा इदमेव कन्यां सम्बोध्य इत्युक्तम्। पुत्र्याः कृते तु स्वेन वक्तुं शक्यते श्वशुरेण नाम स्नुषायाः दृष्ट्या। अतः स्नुषायाः कृते तु साक्षात् वक्तुं न शक्यते सा इदानीमेव आगता अस्ति पुत्रस्य विवाहो जातः स्नुषा इदानीमेव गृहम् आगता अस्ति इदानीं नाम ईषत्कालः जातः तर्हि तत्र तस्याः कृते वक्तुं श्रमः भवति परन्तु सा अन्यथा अनुष्ठानं कुर्वन्नस्ति अन्यथा किञ्चित् करोति अतः साक्षात् तु वक्तुं न शक्यते तस्याः किञ्चित् इदं भवेत् अतः स्वकीया पुत्री अस्ति पुत्रीं सम्बोध्य निरूपणं क्रियते हे पुत्री इदम् इत्थं कर्तव्यमासीत् इत्येवं। वस्तुतः पुत्री किमपि न कृतवती नापि करोति तं विषयं न अनुतिष्ठति स्नुषा एव तं विषयं पश्यति तथापि स्नुषायाः कृते साक्षात् वक्तुं न शक्यते इति कृत्वा एवं प्रयोगाः भवन्ति लोके बहुधा भवति। अन्यस्य शाब्दबोधो भवति इति कृत्वा अन्यस्य सम्बोधनं कृत्वा निरूपणं बहुधा लोके क्रियते तत्र इदानीम् अतिव्याप्तिर्भवति इत्येवं शङ्का। न च यत्र स्नुषां बोधयितुमेव प्रयोगः वस्तुतः स्नुषायाः एव बोधो भवतु इति उच्चैः उच्यते पूर्ववर्तिनः अपि शाब्दबोधो भवति परन्तु साक्षात् हे
स्नुषे एवं करोतु इत्यादि उच्यते तर्हि तस्याः शमः भवति इति कृत्वा इति अतः तथा बोधयितुमेव कन्यां सम्बोध्य प्रयोगः हे पुत्रि एवं करोति इत्युच्यते तथा वाक्यप्रयोगः तत्र इदानीं स्नुषायाम् अतिव्याप्तिः यतोहि वस्तुतः वक्तुः इच्छा विषयीभूता का इति चेत् स्नुषा एव वाक्यप्रयोगे तु यद्यपि तत्र पुत्री इत्येवम् उच्यते सम्बोधनत्वं पुत्र्याः उच्ये भासेतापि तथापि तत्र प्रकृतशाब्दबोध आश्रयः भवतु इति वक्तृच्छा विशेष्यः कः इति चेत् तत्र स्नुषा एव वर्तते इति कृत्वा प्रकृतशाब्दबोधाश्रयत्वप्रकारक वक्तृभिन्न तादृशवक्तृच्छा निरूपितवक्तृभिन्ननिष्ठा विशेषता तत्र स्नुषाणामपि वर्तते इति तत्र अतिव्याप्तिः स्यात् इत्येव इति शङ्का तत्र समाधानं तत्र स्नुषाणाः सम्बोध्यत्वेपि तत् सम्बोधनस्य शब्दतात्पर्यविषयत्वाभावेन तस्यां सम्बोधनप्रथमा अनापत्तेः द्वेधा रीतिर्भवति स्नुषाणाः सम्बोध्यत्वं भवेत् चेदपि सम्बोधनस्य शब्दतात्पर्यविषयत्वं नास्ति इत्येवं तत्र शब्दानुरोधे नाम शब्दतात्पर्यविषयत्वं तत्र सम्बोध्यत्वं द्वेधा विचारो नाम सम्बोध्यत्वं तु इष्यते एव तादृशस्थले यतोहि तत्र प्रकृतशाब्दबोधाश्रयत्वप्रकारक इत्यादि उक्तरीत्या वक्तुः इच्छा तु वर्तते अस्याः स्नुषायाः शाब्दबोधो भवतु इति तु स्पष्टतया इच्छा वर्तते एव अतः सम्बोध्यत्वं वारयितुं नैव पारयामः सम्बोध्यत्वं तु स्वीक्रियते सम्बोध्यत्वं स्वीक्रियते इति कृत्वा अतिव्याप्तिरित्यादिकं नास्ति प्रश्नः अयमस्ति यत् सम्बोध्यत्वं स्वीक्रियते चेत् हे स्नुषे इत्येवं प्रयोगः स्यात् हे कन्ये इति प्रयोगो न स्यात् हे पुत्री इति प्रयोगो न स्यात् हे स्नुषे इति प्रयोगः स्यात् इत्येवम् आपत्तिर्भवति तत्र द्वेधावारणं क्रियते स्नुषायास्तु सम्बोध्यत्वमिष्यते सम्बोध्यत्वमिष्यते चेत् प्रथमविभक्तिरपेक्षते न वा इत्येतावन्मात्रं विचारः तदत्र उच्यते स्नुषाया सम्बोध्यत्वेपि सम्बोधनं भवतु सम्बोध्यत्वं भवतु नाम स्नुषाया तद्वारयितुं नैव शक्नुमः तथापि प्रथमप्रयोगः युज्यते न वा तत्र हे स्नुषे इति प्रथमप्रयोगः भवति न वा इत्येवं विचारः तत्र द्वेधा गतिः तत् सम्बोधनस्य शब्दतात्पर्यविषयत्वाभावेन तस्यां सम्बोधनप्रथमा अनापत्तेः तत्सम्बोधनस्य नाम स्नुषा सम्बोधनस्य शब्दतात्पर्यविषयत्वं नास्ति वक्तृच्छा विषयत्वं वर्तते शब्दतात्पर्यविषयत्वं नास्ति शब्दतात्पर्यविषयत्वम् इत्यागतं चेत् तत्र यथा शब्दानुरोधेन विचारः कर्तव्यः शब्दस्थले तु कन्ये इति शब्दप्रयोगः कृतः पुत्री इति शब्दप्रयोगः कृतः अतः पुत्र्याः शब्दतात्पर्यानुरोधेन स्नुषायाः तत्र इदं नास्ति सम्बोधनप्रथमा न भवति सम्बोधनप्रथमार्थं किम् अपेक्षते वक्तृच्छा विषयत्वम् अपेक्षते सत्यं शब्दतात्पर्यानुरोधेनापि तत्र इदमपेक्षते परन्तु शब्दतात्पर्यविषयत्वं नास्ति अर्थानुरोधेन चिन्तनं मन्यते शब्दानुरोधेन चिन्तनं मन्यते इत्येवम् अतः शब्दतात्पर्यविषयत्वं नास्ति इति कृत्वा किं न भवति सम्बोधनप्रथमा न भवति यदि तु शब्दतात्पर्यविषयत्वमस्ति तर्हि सुतरां स्नुषापदादनन्तरमपि प्रथमविभक्तिः अत्र सम्भाव्यते तात्पर्यविषयत्वसत्त्वे तात्पर्य नाम शब्दतात्पर्यविषयत्वसत्त्वे च भवत्येव सा वक्तृतात्पर्यविषयत्वमस्त्येव शब्दतात्पर्यविषयत्वमस्ति न वा इत्येतावन्मात्रेण सम्बोधनप्रथमा भवति न वा इति विचारः अत्र कर्तुं शक्यते इति सम्बोध्यत्वं तु अस्ति अतिव्याप्तिरिति न लक्ष्यमेव अस्ति प्रथमा भवति न वा इत्यत्र विचारः द्वेधा कृतः अस्ति इति अत एव चेतने एव सम्बोधनं मुख्यम् अत एव यस्मात् अयं शाब्दबोधवान् भवतु इति वक्तुः इच्छा तत्र सम्बोधनशरीरे प्रविष्टा अस्ति शाब्दबोधवत्वं क्व भवति इति चेत् चेतनस्यैव शाब्दबोधवत्वं भवति अचेतनानां तादृशज्ञानवत्वं तु नैव सम्भाव्यते ज्ञानवत्वं तु चेतनानां स्वभावः अस्ति अतः चेतने एव सम्बोधनं मुख्यं वक्तुं शक्यते
इति हे कृष्ण हे राम इत्येवं रीत्या तत्र मुख्यः प्रयोगो भवति। तथापि इदानीं काव्यादिषु अथवा लोके बहुत्र अचेतनेऽपि तत्र सम्बोधनं दृश्यते। तत् कथम् उपपादयितुं शक्यते इति सामान्यतः मेघादिकं दृष्ट्वा मेघदूतमित्यादि मेघादिकं दृष्ट्वा त्वं तत्र गच्छ इत्येवं रीत्या निरूपणं तत्र भवति। तत् कथम् इति चेत् तत्र उच्यते अचेतने तु ज्ञानवत्त्वारोपेण गौणः व्यवहारः। वस्तुतः ज्ञानवत्त्वं नास्ति, आरोप्य व्यवहारः क्रियते। शृणोत ग्रावाणः इत्येवं हे ग्रावाणः यूयं शृणोत इत्येवं। तत्र शृणोत ग्रावाणः इत्यस्मिन् स्थले ग्रावणां तु तत्र ज्ञानवत्त्वं तु न भवति, शाब्दबोधवत्त्वं तु न भवति। अतः तत्र कथं शृणोत ग्रावाणः इति वक्तुं शक्यते? इति चेत् सत्यं तत्र ज्ञानवत्त्वं नास्ति, समवायादिसम्बन्धेन तादृशशाब्दबोधवत्त्वं न भवति। तथापि तत् आरोप्य तथा प्रयोगः क्रियते, ज्ञानवत्त्वारोपः भवति इति इति सामान्यतः उक्तम्। इदं तु प्रथमपरिष्कारानुरोधेन उक्तम्। यतोहि प्रथमपरिष्कारे तादृश प्रकृतशाब्दबोध आश्रयत्व प्रकारक वक्तृभिन्ननिष्ठविशेषिक वक्तृभिन्नविशेषक वक्तृच्छाविषयीभूतशाब्दज्ञानवत्त्वम् इत्यस्ति। अतः तत्र अचेतने शाब्दज्ञानवत्त्वं नास्ति इत्यादि श्रमः। द्वितीयपरिष्कारे तु प्रकृतशाब्दबोधाश्रयत्वनिष्ठप्रकारता निरूपित वक्तृभिन्ननिष्ठाय वक्तृच्छविशेष्यता तद्वत्त्वं विशेषतावत्त्वम् इत्यस्ति। विशेष्यता मुख्यतयापि वक्तुं शक्यते। तत्काले तु इच्छा अन्यादृशी स्वीकृता, आरोपादिकमादाय इच्छा स्वीकृता। इच्छा विशेष्यत्वं तु साक्षात् वक्तुं शक्यते, मुख्यतयैव वक्तुं शक्यते। द्वितीयपक्षे तु मुख्योऽपि वक्तुं शक्यः। मुख्योऽपि नाम मुख्योऽपि व्यवहारः वक्तुं शक्यः इति। नाम किमर्थं विशेष्यता वक्तुमित्यस्ति, विशेष्यता तु सम्भाव्यते। पूर्वं तावत् शाब्दज्ञानवत्त्वमित्यासीत् प्रथमपरिष्कारे। शाब्दज्ञानवत्त्वं तु बाधितम्, अतः गौणः व्यवहारः। विशेष्यता तु न बाधिता इति कृत्वा तत्र मुख्यत्वम् उपपादयितुं शक्यते इति। इदानीम् एतावता अत्र अतिव्याप्त्यादिशङ्कानिरासौ सम्पन्नौ, शङ्का तन्निरासौ निरूपितौ। इदानीं सम्बुद्धिप्रथमार्थस्य अन्वयः, तत्र सम्बुद्धिप्रथमार्थः कः कः भवति, तदन्वयश्च कथं भवति इत्यादि निरूप्यते। अत एव आद्योदाहरणे अभिमुखत्वं कर्तृत्वञ्च इत्युभयं प्रथमार्थः। आद्योदाहरणे आद्योदाहरणेन देवदत्तगामानय इति यत्र सम्बोध्यत्वमप्यस्ति कर्तृत्वमप्यस्ति तादृशस्थले उभयमपि अर्थः प्रथमार्थः इति स्वीक्रियते। अभिमुखत्वमपि प्रथमार्थः, कर्तृत्वञ्च अपि उभयमपि प्रथमायाः अर्थः। तत्र च सम्बन्धः निरूप्यते आधेयत्वं प्रातिपदिकार्थसंसर्गः। अभिमुखत्वे कर्तृत्वे च प्रातिपदिकार्थः आधेयतासम्बन्धेन अन्वेति इत्येवम्। नाम चैत्रगामानय इति यदि वाक्यं स्वीक्रियते, चैत्रनिष्ठ अभिमुखत्वं कर्तृत्वञ्च, चैत्रनिष्ठम् अभिमुखत्वं चैत्रनिष्ठं कर्तृत्वम् इत्येवं तत्र बोधो भवति। इत्येवं तत्र अन्वयः भवति। प्रातिपदिकार्थः आधेयतासंसर्गेण प्रकृत्यर्थे प्रत्ययार्थे अभिमुखत्वे कर्तृत्वे च अन्वयं प्राप्नोति इत्येवम्। अत्र एकत्र अन्वितस्य अपरत्र अन्वयो न भवति इति यः नियमः, सः युगपदुपस्थितस्थले न भवति। अत्र तु अभिमुखत्वकर्तृत्वयोः एकेन पदेन युगपदुपस्थितिरस्ति इति कृत्वा अभिमुखत्वे अन्वितस्य प्रातिपदिकार्थस्य कर्तृत्वे अन्वये बाधकं नास्ति। नाम तत्र क्रमिकता नास्ति, क्रमिकतायाम् अयं दोषः, अत्र क्रमिकता नास्ति इति कृत्वा एकत्र अन्वितस्य अपरत्र अन्वयो न भवति इत्यादि नियमाः अत्र न प्रवर्तन्ते इति। तत्र च आधेयत्वं प्रातिपदिकार्थसंसर्गः, प्रातिपदिकार्थस्य तत्र अन्वये अभिमुखत्वकर्तृत्व अंशे अन्वये आधेयत्वं संसर्गः भवति।
तयोश्च विषयत्वनिरूपकत्वाभ्यां भावनायामन्वयः। तयोः अभिमुखत्वकर्तृत्वयोः विषयत्वनिरूपकत्वाभ्यां यथासङ्ख्यमन्वयः। यथासङ्ख्यमत्र ग्राह्यम्। अभिमुखत्वस्य विषयतासम्बन्धेन भावनायामन्वयः, कर्तृत्वस्य निरूपकतासम्बन्धेन भावनायामन्वयः। तत्र अभिमुखत्वं नाम इदं तु प्रथमपरिष्कारानुरोधेन उच्यते। प्रथमपरिष्कारे प्रकृतशाब्दबोधाश्रयत्वप्रकारक वक्तृभिन्न विशेष्यक वक्तृच्छा प्रकृतशाब्दबोध आश्रयत्वं प्रकृतशाब्दबोधवत्वम् आश्रयत्वमिति न प्रकृतशाब्दबोधवत्वम् इत्येवम् उक्तमासीत्। इदमेव अभिमुखत्वं। तादृशशाब्दबोधवत्वं कृतौ कथं नीयते इति चेत् चैत्रगामानय इति वाक्यं प्रयुक्तं चेत् अत्र कृतिः बुध्यते। गामानयेत् तत्र कृतिर्बुध्यते। भावना बुध्यते। सा च शाब्दबोधे विषयः। अतः शाब्दबोधवत्वं विषयतासम्बन्धेन वर्तते इत्येव। शाब्दबोधवत्वं नाम शाब्दबोधः एव। शाब्दबोधः विषयतासम्बन्धेन तस्यां कृतौ वर्तते। यतोहि गाम् आनय इति वाक्यं प्रयुक्तम्। तदीयशाब्दबोधे कृतिर्विषयः भवत्येव नियमेन आख्यातमस्ति। भावनाविषयः भवत्येव। तर्हि तादृशशाब्दबोधवत्वं नाम शाब्दबोधः एव। शाब्दबोधः विषयतासम्बन्धेन कृतौ अन्वयं प्राप्नोति इति वक्तुं शक्यते। अतः अभिमुखत्वं विषयतासम्बन्धेन कृतौ अन्वेति। द्वितीयः अंशः कर्तृत्वरूपांशः। स निरूपकतासम्बन्धेन अन्वेति इति। कर्तृत्वस्य निरूपकता, यतोहि कारकाणां सामान्यतः निरूपकतासम्बन्धेन क्रियायां भावनानाम् अन्वयः उच्यते। निरूपकतासम्बन्धेन अन्वयः इति प्रथमपक्षानुरोधेन। द्वितीयपक्षे तु पुनः आश्रयत्वनिरूपकत्वाभ्याम् अभिमुखत्वम् आश्रयत्वसम्बन्धेन भावनायाम् अन्वेति, कर्तृत्वं निरूपकतासम्बन्धेनैव अन्वेति। द्वितीयपक्षे वैलक्षण्यं किमिति चेत् तादृशविशेष्यतावत्वम् इत्येवं द्वितीयपक्षे अन्ते आसीत्। प्रकृतशाब्दबोधाश्रयत्वनिष्ठप्रकारतानिरूपित वक्तृभिन्ननिष्ठा या वक्तृच्छविशेष्यता तद्वत्वं विशेष्यतावत्वम् इत्यन्ते अस्ति। तर्हि विशेष्यता एव अभिमुखत्वं। विलक्षण नाम विशेष्यता एव अभिमुखत्वं। तादृश अभिमुखत्वम् आश्रयतासम्बन्धेन तत्र वक्तुं शक्यते। यतोहि वक्तृ अयं पुरुषः शाब्दबोधवान् भवति इत्युच्यते। तत्र आश्रयत्वं नाम तत्र सामानाधिकरणसम्बन्ध इति वस्तुतः एवं वक्तव्यं भवति। यतोहि तादृशविषयता वत्वम् इत्यदि उच्यते। विशेष्यतावत्वमित्यदि उच्यते। तादृश प्रकृतशाब्दबोधः आश्रयत्वनिष्ठप्रकारतानिरूपित वक्तृभिन्ननिष्ठाया विशेष्यता, वक्तृच्छा निरूपिताया वक्तृभिन्ननिष्ठविशेष्यता, तादृशी विशेष्यता आश्रितादिसम्बन्धेन इत्यपेक्षया सामानाधिकरणसम्बन्धेन कृतो वर्ण्यते। यतोहि तादृशविशेष्यता को वर्तते? पुरुषे वर्तते। तत्र कृतिः अपि पुरुषे वर्तते। यतोहि इदानीं प्रथमस्थलानुरोधेन उच्यते। प्रथमस्थले तावत् अभिमुखत्वं कर्तृत्वम् एकस्यैव पुरुषस्य चैत्रगामानयाय यः कर्ता तेव सम्बोध्यः अस्ति इति स्थितिः। तर्हि तत्र कृतिः तस्यैव पुरुषस्य वर्तते। यः सम्बोध्यः स एव कर्ता चेत् कृतिः तत्रैव वर्तते। तर्हि तादृशविशेषता समानाधिकरणा कृतिर्भवति इत्येवम्। कर्तृत्वस्य च निरूपकतासम्बन्धेन अत्र आश्रयत्वमिति इतोपि विचारणीयम्। आश्रयत्वमित्याद्यपेक्षया तत्र सामानाधिकरण्यमिति तु स्वरसतः घटते इति भाति। यतोहि विशेष्यतावत्वं समर्थयितुं शक्यते। यतोहि तादृशवक्तृच्छा विषयता इत्यदि उच्यते। वक्तृच्छा विषयता यथा पुरुषे अस्ति तद्वत् शाब्दबोधेऽप्यस्ति। तादृशशाब्दबोधे यदि इच्छाविषयता अस्ति, शाब्दबोधनिरूपितविषयता यत्र भवति तत्र इच्छाविषयता अपि भवत्येव। यतोहि तत्र सामान्यतः एवं भवति यत्
एतम् उच्यते अणुव्यवसायस्थले उच्यते प्रथमतः अयं घटः इति ज्ञानम् अनन्तरं तादृशज्ञानवान् अहम् इति द्वितीयं ज्ञानम् अणुव्यवसायः भवति द्वितीयज्ञाननिरूपितविषयता प्रथमज्ञाने अस्ति प्रथमज्ञाननिरूपितविषयता घटे अस्ति चेत् सुतरां घटे द्वितीयज्ञाननिरूपितविषयता भवत्येव इति ज्ञानवित्तिवेद्यो विषयः इत्येवं सामान्यतः निरूप्यते यदि ज्ञाने विषयः एकं ज्ञानं द्वितीयज्ञाने यदि विषयः तर्हि प्रथमज्ञाने यः विषयः सः द्वितीयज्ञाने सुतरां विषयः भवत्येव तद्वत् अत्र ज्ञानं शाब्दबोधात्मकं ज्ञानं इच्छायां विषयः अस्ति शाब्दबोध शाब्दबोधस्य विषयः अस्ति कृतिः तर्हि इच्छाविषयत्वमपि कृतौ वक्तुं शक्यते अतः तद्रीत्या आश्रयत्वरूपसंसर्गः वक्तुं परम्परया नेतुं शक्यते तादृशवक्तृच्छा वक्तुं शक्यते परन्तु अत्र श्रमः कः इति चेत् प्रकृतशाब्दबोधाश्रयत्वनिष्ठप्रकारता निरूपित वक्तृभिन्ननिष्ठाया विषयता वक्तृभिन्ननिष्ठाया वक्तृच्छीया विषयता तद्वत्वमित्येवमस्ति अतः निष्ठत्वं तत्र निवेशितं निष्ठत्वनिवे नाम वक्तृभिन्न इत्यनेन कृतिः अपि स्वीकर्तुं शक्यते परन्तु पुरुषः एव तत्र सामान्यतः पुरुष एव अभिप्रेतः इति न अस्तु एवमपि स्वीकर्तुं शक्यते अत्र ईषद् अन्यथा नयनं कर्तव्यं भवति इति अस्तु पुनः आश्रयत्वनिरूपकत्वाभ्याम् अन्वयः अन्त्ये च अभिमुखत्वस्यैव विषयत्वसंसर्गेण आश्रयत्वे नैव वा अन्त्ये च नाम कर्ता अन्यः सम्बोध्यः अन्यः इति यदि स्थितिः हे चैत्र मैत्रः गामानयति हे चैत्र रामः ग्रामं गच्छति यदि स्वीक्रियते हे चैत्र अत्र चैत्रस्य सम्बोध्यत्वं कर्तृत्वं नास्ति रामः कर्ता रामस्य केवलं कर्तृत्वमात्रं सम्बोध्यत्वं नास्ति इत्येवमस्ति स्थितिः अतः अन्त्योदाहरणे नाम द्वितीयोदाहरणे अभिमुखत्वस्यैव प्रथमार्थत्वम् इत्येवम् अभिमुखत्वमेव तत्र कर्तृत्वम् इत्यर्थः न स्वीक्रियते किमर्थं कर्तृत्वम् अन्यस्य वर्तते इति कृत्वा इदमिदभिमुखत्वं तद्विषयत्वसंसर्गेण वा अन्वेति आश्रयत्वसंसर्गेण वा अन्वेति विषयत्व प्रथमपरिष्कारानुरोधेन विषयतासंसर्गेण तादृशशाब्दबोधाश्रयत्वं शाब्दबोधाश्रयत्वं नाम शाब्दबोधः एव शाब्दबोधः विषयतासम्बन्धेन तस्यां कृतौ अन्वेति इति वक्तुं शक्यते रामसमवेतकृतौ रामः ग्रामं हे चैत्र रामः ग्रामं गच्छति इत्यत्र गमनानुकूलजाकृतिः तस्यां कृतौ इदमन्वेति अन्वेन इति वक्तुं शक्यते अथवा आश्रयत्वेनैव द्वितीयपरिष्कारानुरोधेन आश्रयत्वमित्यपि वक्तुं शक्यते अत्र तावत् सामानाधिकरण्यमिति न घटते यद्मया पूर्वमुक्तं प्रथमपरिष्कारे प्रथम उदाहरणे पुनराश्रयत्वमित्यत्र सामानाधिकरण्यमिति वक्तव्यं भवति यतोहि तादृशवक्तृभिन्ननिष्ठा विशेष्यता वस्तुतः पुरुषे वर्तते तादृश तत्रैव कृतिरपि वर्तते अतः सामानाधिकरण्यमिति वक्तुं शक्यते इति पूर्वं निरूपितं परन्तु इदानीं तथा वक्तुं न शक्यते यतोहि कर्तृत्वमन्यस्य सम्बोध्यत्वमन्यस्य अतः तादृशसम्बोध्यत्व सामानाधिकरणेन कर्तुमन्वेति इति कथञ्चिदपि वक्तुं न शक्यते अतः अत्र आश्रयत्वं यत् पूर्वं निरूपितं द्वितीया रीतिः आश्रयत्वस्थले या उक्ता सैव रीतिः अत्र आदर्तव्या भवति का रीतिः इति चेत् विषयतावत्वमित्यत्र वक्तृच्छाविषयतावत्वम् इच्छायां ज्ञानं विषयः ज्ञाने कृतिः विषयः तर्हि सुतराम् इच्छाविषयत्वम् इच्छानिरूपितविषयत्वं ज्ञाने शाब्दबोधे शाब्दबोधनिरूपितविषयत्वं कृतौ तर्हि सुतराम् इच्छानिरूपितविषयत्वं कृतौ भवति तद्विषयविषयस्य तद्विषयत्वम् इत्येवं व्याप्तिः तत् इच्छा तद्विषयः ज्ञानं तादृशज्ञानस्य विषयः अस्ति कृतिः तर्हि तद्विषयविषयत्वम् अस्ति कृतौ तर्हि सुतरां तद्विषयत्वम् आयाति नाम इच्छाविषयत्वम् आयाति इत्येवं रूपेण
इत्येवं रूपेण तत्र किं भवति कृतौ अपि तादृश इच्छाविषयता अस्ति इति वक्तुं शक्यते। इच्छाविषयता केन सम्बन्धेन अस्ति? स्वरूपसम्बन्धेन अस्ति इति कृत्वा तादृशविषयता आश्रयतासम्बन्धेन अन्वयति, स्वरूपसम्बन्धेन अन्वयति इत्यपि वक्तुं शक्यते। सामानाधिकरण्यमिति द्वितीय उदाहरणे नैव वक्तुं शक्यते इति मनसि निधेयम्। इति तत्र पूर्वं यद् उदाहरणद्वयमुक्तं तत्र चैत्र गामानय इति सम्बोध्यस्यैव कर्तृत्वम् अभिप्रेत्य प्रथमम् उदाहरणं चैत्र रामः ग्रामं गच्छति इत्यदि उच्यते तत्र द्वितीयम्। इदानीं तावत् यत्र सामान्यतः प्रथम यस्य कर्तृत्वं वर्तते तत्र नाम लोट् लकारः तत्र चैत्र गामानय इत्येवं लोट् प्रयोगः अस्ति। अत्र सामान्यतः सम्बोध्यस्यैव कर्तृत्वम् इति कदा भवति इति चेत् नियमेन तत्र लोट् प्रयोगः अपेक्षते इति भाति। लट् उच्यते चेत् तत्र अन्यः एव कर्ता भवति। हे चैत्र अस्ति, घटः अस्ति, वर्तते इत्येवं किञ्चित् उच्यते चेत् अन्यः एव तत्र कर्ता भवति। अथवा कदाचिदेवं सम्भाव्यते हे चैत्र त्वम् असि इत्येवम् इत्यपि सम्भाव्यते। नाम अहम् अस्मि न वा इत्येवं अस्मि न वा इत्यस्य कः अभिप्रायः तत्र सर्वे मिलित्वा क्वचित् गच्छन्तः सन्ति सोऽपि अन्तर्भूतो न इति तेन न ज्ञायते। तत्र समुदाये सोऽपि अन्तर्भूतो न ज्ञायते। अतः एकवारं तत्र कन्फर्म् क्रियते अहमस्मि न वा इति पृच्छति हे चैत्र त्वम् असि इत्येवम् उच्यते। हे चैत्र असि इति यदि उच्यते तर्हि स एव कर्ता भवति। लोडेव अपेक्षते इति न सामान्यतः लोड् भवति इत्येवम्। इदानीं द्वितीयोदाहरणे तावत् एवमुक्तमासीत् हे चैत्र रामः ग्रामं गच्छति इति प्रथमात्। तत्र यदि अन्यथा निरूपणं क्रियते तत् अन्यथापि निरूपणं नाम तत्तु अग्रे अस्ति क्षन्तव्यः। चैत्र मैत्रः ग्रामं गच्छतु इति मया वक्तव्यमासीत्। सम्बोध्यत्वमन्यस्य कर्तृत्वमन्यस्य परन्तु लोट् लकारः वर्तते इत्येवं मया अन्यस्य अवतरणिका दीयमानमस्ति। ततः पूर्वम् अन्य कोटिरस्ति अत्र तत्र इदं सर्वं भावनायाम् अन्वयः इत्येवं तत्र निरूपितं। विषयत्वनिरूपकत्वाभ्यां भावनायाम् अन्वयः आद्योदाहरणे तत्र द्वितीयोदाहरणे आश्रयत्वसंसर्गेण विषयत्वस्य अन्वयः इत्येवं तावत् तत्र निरूपितं विषयत्वस्य अन्वयेन अभिमुखत्वस्य विषयत्वसम्बन्धेन वा आश्रयतासम्बन्धेन वा अन्वयः द्वितीयोदाहरणे इत्येवं तत्र निरूपितम्। इदं सर्वं कदा स्यात् भावना वर्तते चेत् वक्तुं शक्यते। चैत्र गामानय चैत्र रामः ग्रामं गच्छति इत्यादिषु स्थलेषु भावनायाः आख्याता प्रयोगः वर्तते इति कृत्वा भावना सद्भावात् तत्र तथा अन्वयः वक्तुं शक्यते। परन्तु यत्र आख्यातं न भवति तत्र का गतिः इत्येवं शङ्का। तत्र उत्तरमपि उच्यते चैत्र मैत्रः कीदृशः इत्यादावपि अस्तिर्भवन्ति इत्यादिना क्रियापदाध्याहारस्य आवश्यकत्वात् शाब्दबोध अविघातः। चैत्र मैत्रः कीदृशः इति प्रश्नः। अत्र तावत् आख्यातमेव नास्ति एतत् पदप्रयोगस्तु वर्तते परन्तु आख्यातमेव तत्र न वर्तते इति तर्हि तद् कथं तत्र अनेन सम्बन्धेन अन्वयः इत्यादि वक्तुं शक्यते। अनेन सम्बन्धेन नाम विषयत्वादिसम्बन्धेन आश्रयत्वादिसम्बन्धेन अभिमुखत्वस्य भावनायामन्वयः कथं वक्तुं शक्यते। अत्र भवदुक्तस्य व्यभिचारः भवति किल भावनायामन्वयः इति प्रश्नः। तत्र किमुच्यते अस्तिर्भवन्ति परः प्रथमपुरुषे अप्रयुज्यमानोऽप्यस्तीति या व्युत्पत्तिः कात्यायन वार्तिकं वर्तते तदनुसारेण इत्यादिना क्रियापदाध्याहारस्य आवश्यकत्वात् अवश्यमत्र क्रियाशब्दः अध्याहर्तव्यः एव भवति। प्रथमपुरुषे अप्रयुज्यमानोऽप्यस्ति नाम तत् वर्तते इत्यभिप्रायः। अतः आवश्यकत्वात् शाब्दबोधविघातः अतः तत्र अभिमुखत्वस्य नाम अनेन सम्बन्धेन अन्वयः वक्तुं शक्यते। विषयत्व आश्रयत्वादि संसर्गेण अन्वयः वक्तुं शक्यते। शाब्दबोधविघातः नास्ति शाब्दबोधः सुलभतया तत्रापि प्रतिपादयितुं शक्यते एव इत्येवम्।
इति। चैत्र मैत्रः ग्रामं गच्छतु इदमेव मया पूर्वम् उक्तुम् आरब्धमासीत्। तत्र सामान्यतः चैत्रगामान् इत्यत्र यः सम्बोध्या स एव कर्ता चेत् तत्र लोड् दृष्टा अस्ति पूर्वम्। इदानीम् अन्यद् वर्तते, चैत्र मैत्रः ग्रामं गच्छतु इत्येव। अत्र तावत् स्थितिः एवं चिन्तनीया। कश्चित् तत्र ज्येष्ठो वा भवतु कनिष्ठो वा भवतु प्रार्थनां करोति। चैत्रः इति कश्चन अध्यापकः वर्तते। चैत्रः इति अध्यापकः, मैत्रः इति शिष्यः इत्येवं भवतु। तत्र मैत्रस्य गृहे कश्चन कार्यक्रमः वर्तते, नाम शिष्यस्य गृहे कश्चन कार्यक्रमः वर्तते। तेन अतः शिष्येण गन्तव्यमस्ति कार्यक्रमार्थं। परन्तु सः इदानीं गुरुकुले वसति, चैत्रस्य गृहे वसति। चैत्रः अध्यापकः तत्कुले वसति, नाम तदीयगृहे वसति इत्येवमस्ति स्थितिः। तर्हि मैत्रः शिष्यः चैत्रस्य अध्यापकस्य अनुमतिं विना गृहे गन्तुं न प्रभवति इत्येवमस्ति स्थितिः। तदर्थञ्च अन्यः कश्चन आगत्य अध्यापकस्य निकटे वदति, हे चैत्र, हे अध्यापक, मैत्रः ग्रामं गच्छतु, यतोहि तस्य गृहे कश्चन कार्यक्रमः वर्तते, अतः मैत्रः ग्रामं गच्छतु इत्येवं वदति। तर्हि अत्र अध्यापकः सम्बोध्यः अस्ति, कर्ता अस्ति अत्र अन्यः छात्रः कर्ता अस्ति। गमनानुकूलकृतिः छात्रस्य वर्तते, सम्बोध्यत्वं तु अध्यापकस्य वर्तते। तत्र प्रार्थना अपि अस्ति इत्येवमस्ति स्थितिः। अत्र इदानीं अयमप्यंशः अधिकतया द्योत्यते। यथा चैत्र गामानयि इत्यत्र चैत्रस्य कर्तृत्वं द्योत्यते। सम्बोध्यत्वं तु अस्ति एव, परन्तु सम्बोध्यत्वेन सह कर्तृत्वमपि चैत्रस्य अस्ति इति यथा प्रतीयते, तद्वत् तत्र चैत्र मैत्रः ग्रामं गच्छतु इति उच्यते। तर्हि चैत्रस्य तत्र अनुमतिरपेक्षते इत्यपि अवगम्यते। यतोहि सः अध्यापकः अस्ति। अध्यापकं सम्बोध्य शिष्यस्य कर्तृत्वम् अभिप्रेत्य अन्यः कश्चन पुरुषः प्रार्थयते इति अस्ति स्थितिः। इत्यादौ तु तादृशस्थले कथम् इति चेत् लोडर्थप्रार्थनाविषयीभूतायां भावनायां निरुक्तसम्बन्धेन सम्बोध्यत्वस्य स्वरूपसम्बन्धेन स्वनिष्ठव्यापारप्रयोज्यत्वस्य च अन्वयः। तत्र अर्थद्वयं सम्बोधनप्रथमायाः अर्थद्वयं भवति, सम्बोध्यत्वम् एवञ्च स्वनिष्ठव्यापारप्रयोज्यत्वम् इत्येवम् अर्थद्वयं। स्वनिष्ठव्यापारप्रयोज्यत्वम् इत्यस्य स्वं सम्बोध्यः, तन्निष्ठः व्यापारः, अनुमतिरूपव्यापारः, तत् प्रयोज्यत्वं कृतो अस्ति। सः यद्यनुमन्यते, अध्यापकः यद्यनुमन्यते, तर्हि छात्रस्य कृतिः सम्भवति। अध्यापकेन यदि निराक्रियते तर्हि छात्रेण गृहं गन्तुं न शक्यते, ग्रामं गन्तुं न शक्यते इति स्थितिः। अतः स्वनिष्ठ नाम सम्बोध्यनिष्ठः यः व्यापारः अनुमतिरूपव्यापारः, तादृश अनुमतिप्रयोज्यत्वं कृतो अस्ति इति। अनुमतिप्रयोज्यत्वं कृतो अस्ति वस्तुतः। इदं यत् अनुमतिप्रयोज्यत्वं प्रथमा विभक्तेरर्थो भवति एतादृशस्थले। चैत्र, हे चैत्र, मैत्रः ग्रामं गच्छतु इत्यादिषु स्थलेषु सम्बोध्यत्वं स्वनिष्ठव्यापारप्रयोज्यत्वम् इत्यर्थद्वयं। सम्बोध्यत्वं तु निरुक्तसम्बन्धेन अन्वेति, विषयत्वेन आश्रयत्वादिना सम्बन्धेन अन्वेति। स्वनिष्ठव्यापारप्रयोज्यत्वं तु स्वरूपसम्बन्धेन अन्वेति इत्येवम्। तत्र प्रातिपदिकार्थस्य अन्वयः प्रयोज्यत्वस्थले प्रातिपदिकार्थस्य स्वनिष्ठ व्यापारनिरूपितत्वसम्बन्धेन अन्वयः, अथवा तत्र व्यापारप्रयोज्यत्वम् इत्यर्थः स्वीक्रियते चेत् एकदेशे व्यापारे स्वनिष्ठत्वस्य नाम प्रातिपदिकार्थः निष्ठत्वसम्बन्धेन अन्वेति इति वा वक्तव्यम् इति एवं तत्र स्वीकार्यं भवति। तदपेक्षया प्रयोज्यत्वमित्येतावन्मात्रम् अर्थः। चैत्रः प्रयोज्यत्वे
स्वनिष्ठव्यापारनिरूपितत्वसम्बन्धेन अन्वेति इत्यपि वक्तुं शक्यते, शमः नास्ति इति। इति तत्र गच्छतु इत्यादिषु स्थलेषु तथा प्रार्थनाविषयीभूतायां भावना, अत्र प्रार्थना अस्ति, लोडर्थभूताया प्रार्थना, तद्विषयीभूता भावना कृतिः, तस्यां कृतौ तत्र एतेषां सम्बोध्यत्वस्य प्रयोज्यत्वस्य च अन्वयः वक्तुं शक्यते इत्येव। प्रतीत्यनुसारेण तत्तदर्थकलोडादेरेव तात्पर्यग्राहकत्वात्। इदं प्रयोज्यत्वं भासते इति प्रयोज्यत्वं कथं भवता स्वीकर्तुं शक्यते? चैत्रगामानय इत्यत्र न प्रतीयते, चैत्रः मैत्रः सुन्दरः अस्ति इत्यादौ अपि न प्रतीयते, अत्र कथं व्यापारत्वादिकं प्रतीयते इति चेत् प्रतीत्यनुसारेणैव अस्माभिरुच्यते। अतः तत्तदर्थकलोडादेरेव, तादृशप्रार्थनार्थकलोडस्ति चेत् अनुमितिसम्बन्धि प्रार्थनाविषयक अनुमितिसम्बन्धि प्रार्थनाविषयकलोडस्ति चेत् तत्र अनुमितिप्रयोज्यत्वादिकमपि बुध्यते इत्येवम्। अतः तादृशलोडादेरेव तात्पर्यग्राहकत्वं स्वीक्रियते इति कृत्वा एतादृशानाम् अर्थानां तात्कालिकी प्रतीतिः, नाम तत्र स्थलविशेषे प्रतीतिः उपपादयितुं शक्यते इत्येवम्। अत्र च प्रथमादेशविशेषाणामेव सम्बोधने शक्तिः पृथगनुशासनबलात्। प्रथमात्वं शक्ततावच्छेदकमिति न भवति, यतोहि आदेश श्रूयमाणः अपेक्षते, अतः आदेशविशेषाणामेव सम्बोधने शक्तिः इत्येवं स्वीक्रियते। कदाचित् एङ् ह्रस्वात् सम्बुद्धे इति लोपो भवति, कदाचित् अन्यत् गुणादिकं भवति, अतः गुणादिकं न, अम्बार्थनद्योर्ह्रस्वः इति ह्रस्वादिकं भवति, सम्बुद्धौ च इत्यादौ एकारः अपि भवति, ह्रस्वस्य गुणः इति गुणादिकमप्यस्ति इति अन्यथा अपि भवति। तदभिप्रेत्य तादृश आदेशविशेषः यः वर्तते स एव तत्र शक्तः भवति। आदेशविशेषाणामेव सम्बोधने शक्तिः पृथगनुशासनमस्ति इति कृत्वा पृथगनुशासनम् एतदेव। एङ् ह्रस्वात् सम्बुद्धेः, सम्बुद्धौ च अम्बार्थनद्योर्ह्रस्वः, अनन्तरं ह्रस्वस्य गुणः इत्येवं रूपेण पृथग् अनुशासनं यस्माद् वर्तते तदन्यथा अनुपपत्य ते एव आदेशविशेषा एव शक्ताः भवन्ति श्रूयमाणत्वात्। अन्यथा सामान्यतः ये शास्त्रज्ञाः भवन्ति तेषां तत्र इं प्रथमा विभक्तिः इत्यादि न ज्ञायते, परन्तु शब्दश्रवणमात्रेण अर्थबोधस्तु तेषां भवति, अतः तादृशस्थले पुनः शक्तिभ्रमः कल्पनीयः, तदपेक्षया श्रूयमाणशब्दस्यैव शक्तत्वं भवतु इत्येवम्। हे शब्दादिकं तात्पर्यग्राहकं, तत्र हे शब्दः अस्ति चेत् सम्बोध्यत्वं प्रथीयते इत्याद्यपेक्षा नास्ति, तत्तु तात्पर्यग्राहकमेव अस्ति। हे शब्दस्य सम्बोध्यत्वं शक्यार्थः इति न, तत्तु केवलं तात्पर्यग्राहकमेव भवति। व्यापारप्रयोज्यत्वादौ तु लक्षणा एव, इदानीं यदुक्तं तत्तद्लोडादेः तात्पर्यग्राहकत्वं स्वीकृत्य व्यापारप्रयोज्यत्वं लक्ष्यते, सः शक्यार्थो न भवति इत्येवं, शक्यार्थः न भवति, अतः सः अंशः तत्र प्रतीत्यनुसारेण लक्ष्यते इत्येवं। तात्पर्यग्राहकमपि निरूपितम्, अतः लक्षणया एतेषां बोधः भवति इत्येवं। मूले अत्र सम्बोध्यत्वस्य अव्याप्त्यतिव्याप्त्यादि विषयः अव्याप्तिरिति नास्ति, अतिव्याप्तिशङ्का आसीत्, तद्वारणं कृतं। सम्बोध्यत्वस्थले शब्दस्य अर्थः कः, नाम अर्थो नाम कः अर्थः तत्र भासते शाब्दबोधे इत्यादि, तस्य अन्वयः कथम् इत्यादिकमपि निरूपितं। कस्य शक्ततावच्छेदकमपि किम् इति चेत् आदेशविशेषत्वम् इत्यादिकमपि तत्र निरूपितमस्ति इत्येव। क्वचित् लक्षणः भवति, सोऽपि अंशः तत्र दर्शितः इत्येवं मूले विचारः सम्पन्नः। तदुत्तरकाले व्याख्याने अत्र विचारः भवति, कन्यां सम्बोध्येति, कन्यां सम्बोध्य अन्यस्मिन् तादृशवाक्यस्य प्रयोगे इत्यर्थः। सम्बोधन नाम हे पुत्री इत्येव भवति, कन्या नाम अत्र पुत्री इति स्वीक्रियतां, कन्यां सम्बोध्य नाम पुत्रीं सम्बोध्य अन्यस्मिन् अन्यस्य शाब्दबोधो भवति इति कृत्वा तादृशवाक्यशब्दप्रयोगः क्रियते। तादृशस्थले पूर्वोक्तलक्षणस्य अतिव्याप्तिर्भवति किल, सम्बोध्यत्वस्य अतिव्याप्तिरस्ति
प्रकृतशाब्दबोधाश्रयत्वं तु अस्ति। नाम शाब्दबोधाश्रयत्वप्रकारकवक्तृभिन्न निष्ठा या वक्तृच्छाविशेषता सा वर्तते स्नुषायाम्। परन्तु प्रथमे भक्तिर्नास्ति इत्येवं रूपेण इति व्याप्तिरिति समाधत्ते तत्र इति। तत्सम्बोधनस्य शब्दतात्पर्यविषयत्वे प्रथम इष्टैव इत्याह तात्पर्येति। शब्दतात्पर्यविषयत्वमस्ति न वा इति विचारः। यदि शब्दतात्पर्यविषयत्वं नास्ति प्रथमविभक्तिर्न भवति, यद्यस्ति प्रथमविभक्तिः सुतरां भवति तात्पर्येति। सा सम्बोधनप्रथमा भवत्येव, सा नाम सम्बोधनप्रथमा भवत्येव तत्सत्त्वे। अत एव चेतने एव मुख्य सम्बोधनं मुख्यम् इत्येवम् उक्तम्। अत एव नाम सम्बोधनत्वस्य ज्ञान इच्छीय विषयता घटितत्वादेव। ज्ञानविषयिणीया इच्छा, तादृश इच्छाविषयत्वं घटितमस्ति इति कृत्वा तद् मुख्यतया चेतने एव वक्तुं शक्यते। अचेतने तु गौणः व्यवहारः। क्व इति चेत् शृणोतग्रावाणः इत्यादौ। शृणोतग्रावाणः इति मन्त्रे आयाति। तत्र यदा सोमस्य अभिषवः क्रियते तत्काले एवम् उच्यते शृणोत। ग्रावभिरभिषवः क्रियते तत्काले एवम् उच्यते शृणोतग्रावाणः इति। अभिषवकाले ग्रावभिः यदा अभिषवः क्रियते, सोमलतायाः कुट्टनं क्रियते, तत्र तु शब्दः आयाति। तं शब्दं शृणोतु इत्येवम् अभिप्रायेण शृणोतग्रावाणः इत्येवम्। द्वितीयपक्षे तु इच्छीय विषयता घटितद्वितीयपक्षे तु इति। तत्र द्वितीयपक्षे तु मुख्योऽपि वक्तुं शक्यः। कः द्वितीयः पक्षः इति चेत् इच्छीय विषयता घटितपक्षः। पूर्वं तावत् ज्ञानवत्वम् इत्येवम् आसीत्, इदानीं तादृश इच्छा विषयतावत्वम् इति। तस्मिन् पक्षे मुख्योऽपि व्यवहारः वक्तुं शक्यते, शक्यः व्यवहारः वक्तुं शक्यः इत्यर्थः। अत एव आद्योदाहरणे अभिमुखत्वम् इत्यत्र। अत एव इत्यस्य सम्बोधनस्य चेतने एव सम्भवादेव। सम्बोधनं विशेषतश्चेतने एव भवति इति कृत्वा आद्योदाहरणे सम्बोध्यस्य आख्यातार्थसामानाधिकरण्यसत्तास्थले आख्यातार्थकृति सामानाधिकरण्यं यदि सम्बोध्यत्वस्य वर्तते, तत्र सम्बोध्यस्येत्यस्य सम्बोध्यत्वस्य इत्युच्यते चेत् सम्यक् भवति। सम्बोध्यत्वस्य आख्यातार्थकृतिसामानाधिकरण्यं यत्र वर्तते, चैत्र गामानय इत्यादिषु स्थलेषु। अभिमुखत्वम् इति अभिमुखत्वस्य परिष्कारः उक्तः तावतापि। सादरत्वं तद्व्यञ्जकञ्च मुखपरावृत्त्यादि इदमेव अभिमुखत्वम् इत्यनेन विवक्षितम्। आदरेण सहिततया उच्यते। आदरेण सहिततया उच्यते इति न, तस्य आदरसहितत्वं भवति। यः अभिमुखः सः तस्मिन् वाक्यानुसारेण सः आदृतः भवति इत्येव। तद्व्यञ्जकमुखपरावृत्त्यादिकमपि भवति। प्रथमार्थः नाम सम्बोधनप्रथमार्थः विषयत्वेति। अभिमुखत्वस्य विषयत्वेन कर्तृत्वस्य निरूपकत्वेन च इत्यर्थः। विषयत्वनिरूपकत्वाभ्याम् अन्वयः, भावनायाम् अन्वयः इत्युक्तम्। विषयत्वं कस्य सम्बन्धः इति चेत् अभिमुखत्वस्य विषयतासम्बन्धेन अन्वयः, कर्तृत्वस्य निरूपकतासम्बन्धेन अन्वयः। अन्त्ये च इति अन्त्ये च नाम द्वितीयोदाहरणे इत्यर्थः। द्वितीयोदाहरणं किं? देवदत्त चैत्रः गामानयति इति द्वितीयोदाहरणं। तत्र तदपि स्थलं कीदृशं? सम्बोध्यस्य आख्यातार्थसामानाधिकरण्या भावस्थले। अत्र पूर्वं सम्बोध्यत्वम् आख्यातार्थसमानाधिकरणमासीत्। इदानीं सम्बोध्यस्य आख्यातार्थसामानाधिकरणं न वर्तते इति स्थितिः। आख्यातार्थकृतिः चैत्रस्य, सम्बोध्यत्वं देवदत्तस्य इत्येवमस्ति स्थितिः। ननु क्रियापदप्रयोगाभावे कथमन्वयः? अतः चैत्र मैत्रः कीदृशः इत्यादावपि इति अश्रूयमाणक्रियापदकेऽपि इत्यर्थः। सर्वत्र भावनायाम् अन्वयः इत्युच्यते, किन्तु अन्यत्रापि शब्दप्रयोगो दृश्यते भावनां विना।
तत्र अध्याहारः कर्तव्यः इत्येवं तृतीयं स्थलं दर्शितं। चतुर्थं स्थलं प्रार्थनाबोधकलोडन्तघटिते विशेषणः ग्रामं गच्छतु इति निरुक्तसम्बन्धेन नाम विषयतासम्बन्धेन निरुक्तसम्बन्धेन सम्बोध्यत्वस्य नाम विषयत्वम् आश्रयत्वं वा मतभेदेन स्वनिष्ठ इति स्वं सम्बोध्य व्यक्तिः तन्निष्ठः यः व्यापारः मैत्रीयग्रामगमनानुकूलप्रार्थनारूपः तत्प्रयोज्यत्वं तत्र प्रार्थनारूपव्यापारः न चैत्रस्य प्रार्थना इति न भवति प्रार्थना वक्तुः अस्ति वक्तुः प्रार्थना भवति चैत्रस्य अनुमतिः रूपव्यापारः भवति अत्र प्रार्थनारूपव्यापारः इत्यपेक्षया अनुमतिरूपव्यापारः इति वक्तुमुचितम् यतोहि वक्तुः प्रार्थना वर्तते यथा अन्यत्रापि यजेत स्वर्गकामः इत्युच्यते तत्र प्रवर्तना प्रतीयते प्रवर्तना कस्य वक्तुः प्रवर्तना सामान्यतः यजेत इत्यत्र ईश्वरः नाङ्गीक्रियते तदन्यत् गामानय इति भवतु गामानय इत्यत्र प्रवर्तना बुध्यते प्रवर्तना कस्य वक्तुः अनन्तरम् इदमेवं करोतु इति प्रार्थनायां यदि शब्दप्रयोगः क्रियते तावदेवस्य निकटे किञ्चित् उच्यते मह्यं विद्यां यच्छतु इत्येवं किञ्चित् प्रार्थ्यते प्रार्थना कस्य वक्तुः प्रार्थना भवति हे देव विद्यां प्रयच्छतु इत्यत्र देवस्य प्रार्थना नास्ति वक्तुः प्रार्थना वक्तृनिष्ठा प्रार्थना वर्तते अतः तत्र मैत्रीयग्रामगमनानुकूलप्रार्थना नाम मैत्रीयग्रामगमनानुकूल प्रार्थना नाम चैत्रनिष्ठप्रार्थना वा न भवति अत्र मैत्रनिष्ठप्रार्थनापि नास्ति चैत्रनिष्ठप्रार्थनापि नास्ति अत्र शब्दानुरोधेन पश्यामश्चेत् स्वं सम्बोध्य व्यक्तिः सम्यक् अस्ति तादृशव्यक्ति तन्निष्ठः नाम सम्बोध्य व्यक्तिनिष्ठः व्यापारः प्रार्थनारूपः न भवति अत्र सम्बोध्य व्यक्तौ प्रार्थनारूपव्यापारो नास्ति वक्तुः तद्वर्तते सम्बोध्य व्यक्तौ तादृश अनुमतिरूपव्यापारः वर्तते प्रार्थनानुसारेण अनुमतिः काचन दीयते गच्छतु इत्येवम् अनुमतिरूपव्यापारः इत्युच्यते चेत् सुलभं भवति तत्प्रयोज्यत्वं भावनायाम् अस्ति इत्येवम् अत्र च प्रथमादेशविशेषाणामेव इत्येवम् एतदुदाहरणेषु इति प्रथमादेशे इति प्रथमायाः आदेशविशेषः कथम् एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रविहितः सम्बुद्धिलोपाख्यः आदेशः क्वचित् भवति हे राम इत्यादिषु सम्बोधनस्य लोपः वर्तते प्रथमायाः लोपः अस्ति अतः लोपाख्यः आदेशः अस्ति तथा प्रथमनिमित्तकाः आदेशविशेषाः सम्बुद्धौ च इत्याबन्तस्य एकारः हे रमे सम्बुद्धौ च इत्यत्र एकारो भवति आबन्तस्थले एकारो भवति रमा ए रमेति आबन्तस्य एकारो भवति तत्र गुणः क्रियते इदं भवति चेत् एकारो भवति अम्बार्थनद्योर्ह्रस्वः इत्यत्र ह्रस्वः हे अम्ब हे गौरी इत्येवम् अम्बार्थकशब्दाः ये वर्तन्ते नदी संज्ञकाः तत्र ह्रस्वो भवति हे अम्ब हे गौरी इति ह्रस्वो भवति ह्रस्वादनन्तरं लोपः एङ् ह्रस्वात् सम्बुद्धे इत्यत्र लोपो भवति अनन्तरं हे रमे इत्यत्रापि विभक्तेर्लोपः अस्ति प्रातिपदिकस्य एकारो भवति प्रातिपदिकान्तस्य एकारो भवति इति अनन्तरं ह्रस्वस्य गुणः इति गुणः हे हरे इति अत्रापि एङ् ह्रस्वात् सम्बुद्धे इत्यत्र सम्बुद्धेर्लोपो भवति विभक्तेर्लोपो भवति प्रातिपदिकस्य गुणः भवति हे हरे हे विष्णु इत्येवम् एतेषां सम्बोधने शक्तिः एतेषां सर्वेषामपि सम्बोधने शक्तिर्वक्तुं शक्यते इति गच्छेत्यादौ आख्यातलोपे शबादेर्भावनायां शक्तिरिव न तु रामः हरिरित्यादौ विसर्गादेः गच्छ इत्यादिषु स्थलेषु तत्र आख्यातस्य लोपो भवति तत्र लुप्यमानं शिष्यमानं लुप्यमान अभिधायि इति कश्चन न्यायः यत् अवशिष्यते तत् लुप्तशब्दस्य यः अर्थः तस्य अभिधायि भवति वाचको भवति इत्येव
लक्षकः भवति इति अस्मद्रीत्या वक्तव्यम्। शिष्यमानः लुप्यमानार्थाभिधायी इति न्यायेन यद् लुप्तं तदर्थः अवशिष्टेन बुध्यते इत्येवम्। अतः शबादेः भावनायां यथा शक्तिः स्वीक्रियते तत्र आख्यातस्य लोपो जातः। आख्यातलोपो भवति चेदपि तत्र शब्विकरणं तु वर्तते। अतः आख्यातस्य यः अर्थः लुप्तस्य यः अर्थः सः शिष्येण अभिधीयते। शिष्येण नाम अवशिष्टः यः भागः तादृश अवशिष्टेन भागेन अभिधीयते। अतः शिष्यमानं लुप्यमानार्थ अभिधायि इत्यादिना तत्र यथा उच्यते शबादेर्भावनायां शक्तिः यथा उच्यते तद्वत् अत्रापि वक्तव्यं भवति इति। तद् अत्रापि नाम हे हरे हे विष्णु इत्यादिषु हे राम इत्यादिषु स्थलेषु तथा निरूपणं कर्तव्यं भवति। रामः हरिः इत्यादौ यथा विसर्गस्य शक्तिः तद्वत् अत्र वक्तुं न शक्यते, विसर्गः लुप्तः अस्ति इति कृत्वा। पृथगनुशासनात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथम इत्याद्यनुशासनात् पृथक् सम्बोधने चैत्यनुशासनात् पृथक् निरूपितमस्ति इति कृत्वा। पृथगनुशासनबलात् कस्मात् पृथगनुशासनं पृथक् इति कस्मात् किम् अपेक्षया इति जिज्ञासायां प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथम इति यदनुशासनं तदपेक्ष्य पृथक् एतैः सम्बोधनस्य किञ्चित् अनुशासनान्तरं कृतमस्ति तद्बलात् आदेशविशेषस्यैव तत्र शक्तिर्वक्तव्या भवति। तत्र सु औजस् इत्यादीनां वक्तुं न शक्यते, सङ्कीर्णता भवति इति। ननु सम्बोधनस्य प्रथमार्थत्वे हे है भो इत्यादीनां प्रयोगो न स्यात्, प्रथमैव तदर्थलाभादिति चेत् इष्टापत्तिः हे शब्दादिकं तु तात्पर्यग्राहकम् तदपेक्षते इति निर्बन्धः नास्ति। ननु प्रार्थनार्थकलोडन्तसमभिव्याहारे व्यापारप्रयोज्यत्वस्य विभक्त्यर्थत्वं न युक्तम् अनुशासनाभावादित्यतः व्यापारप्रयोज्यत्वादौ लक्षणा इति। यत्र अनुशासनं नास्ति तथापि अर्थः प्रतीयते तत्र लक्षणा स्वीक्रियते तावदेव। लक्षणैव कीदृशी लक्षणा? साम्प्रतिकी लक्षणा इत्येवम्। अतः सम्बोधनप्रथमायाः कश्चन अर्थः अभिमुखत्वादिरूपः अर्थः कर्तृत्वं क्वचित् भवति क्वचित् न भवति, क्वचित् व्यापारप्रयोज्यत्वं लक्ष्यते इत्येवं रूपेण तत्र अर्थाः प्रतीयन्ते। तेषां सर्वेषाम् अर्थानाम् अन्वयः अपि प्रदर्शितः इत्येवम् अंशः दृष्टः। अग्रे तावत् नैयायिकमते अनुपपत्तिः प्रदर्श्यते, तदग्रिमकक्षायां भवतु। नमस्कारः।